श्रीगणेशाय नमः। अथ श्रीरामद्वादशनामस्तोत्रम्। प्रथमं श्रीधरं विद्यात्, द्वितीयं रघुनायकं, तृतीयं रामचन्द्रं च, चतुर्थं रावणान्तकं, पञ्चमं लोकपूज्यं च, षष्ठमं जानकीपतिं, सप्तमं वासुदेवं च, श्रीरामं चाष्टमं तथा, नवमं जलदश्यामं, दशमं लक्ष्मणाग्रजम्, एकादशं च गोविन्दं, द्वादशं सेतुबन्धनं। द्वादशैतानि नामानि यः पठेत् श्रद्धयान्वितः, अर्धरात्रे तु द्वादश्यां कुष्ठदारिद्र्यनाशनम्, अरण्ये चैव सङ्ग्रामे अग्नौ भयनिवारणं, ब्रह्महत्यासुरापानं गोहत्यादिनिवारणं, सप्तवारं पठेन्नित्यं सर्वारिष्टनिवारणं, ग्रहणे च जले स्थित्वा नदीतीरे विशेषतः, अश्वमेधशतं पुण्यं ब्रह्मलोकं गमिष्यति। इति श्रीस्कन्दपुराणे श्री उमामहेश्वरसंवादे श्रीरामद्वादशनामस्तोत्रम्। शुभं भवतु, शुभं भवतु, शुभं भवतु।